गायत्र्याः एव व्याख्यानम् इति प्रतिपादितम्। मुद्गलोपनिषदि न जाने कस्मिन् उपनिषदि गायत्री अर्थः गायत्र्यर्थपरः पुरुषसूक्तम् इति प्रतिपादितं केनचित् व्याख्यात्रेण। तथा तु नास्ति, तस्मिन् केनचित् व्याख्यात्रिणा एवं प्रतिपादितं। तु तस्मिन् तत् सवितुः नः यः इत्यादि सर्वनाम्नां पुरुषसूक्ते यत्किमपि ये सन्निविष्ट किं वर्तते तत्र किम् आसीत् सन्निहित सन्निविष्ट प्रस्तुत्या सन्निविष्ट प्रस्तुतिपरः सर्वनामः भवति। तत् ततः अपि पुरुषसूक्तादपि आहर्तुं शक्यते। तथापि तावानस्य इति मन्त्रे अविधायकशब्दो नास्ति इति न तत् प्रतिपादनमत्र शङ्कनीयम्। तथापि अग्रे ब्रह्मश्रुत्योर्वेदवाचितया छन्दोविधायकत्वम् अभिप्रेतं शङ्कावादिना इत्यपि दर्शयितुं सूत्रभाष्योर अविधानग्रहणम्। सौत्रेण नया विवक्षितं छन्दोविधानान् अनुपत्तिम् आह। नया कति छन्दो विधानान् न इति अत्र नय इति व्यवहारे नय इति प्रयोगेन तत्र छन्दस्य निषेधः वर्तते। छन्दो विधानान् न नेति चेत् न। तावानस्य इति पुरुषसूक्तपठितो मन्त्रः इह प्रकृतार्थविषयत्वेन अवतारितः। यद्यपि प्रत्यक्षं गायत्रीपरत्वम् अस्य न प्रदीयते, तथापि अत्र विषयत्वेन प्रकृतार्थविषयत्वेन अवतारितः। अस्मिन् गायत्र्याः अर्धसन्दर्भे प्रासङ्गिकत्वात् ततः अवतारितः। पुरुषसूक्ते च सहस्रशीर्षे इत्यादि विशेषविषये नास्ति छन्दसः प्रतिपाद्यत्वप्रसक्तिः। प्रत्युत छन्दांसि जक्रिरे तस्मादिति सर्वेषां छन्दसां तत्प्रतिपाद्य पुरुषकार्यकोटौ आम्नानं दृश्यते। ततः अतस्तत्र सर्वभूतपादत्वकथनं न गायत्री स्थावकत्वेन योजयितुं शक्यम्। तत्र गायत्र्याः स्थावकत्वेन सर्वपादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि इति त्रिपदा षट्पदा इत्यादि परत्वम् अत्र अस्य न सुसङ्गतम्। कथं न सङ्गतं? यतोहि छन्दागुंसि जज्ञिरे ऋजस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् युस्तस्मात् अजायत इत्यादि मन्त्रेभ्यः ऋग्यजुः साम्नां वेदत्रय्याः अपि पुरुषात् एव उत्पत्तेः श्रवणात् तत्र गायत्र्याः येषु एव अन्तर्भावात् ऋग्यजुः एव अन्तर्भावात् गायत्र्याः तत्र गायत्र्याः इति तत्त्रिपातोर्धौदैक् इत्यत्र गायत्र्याः प्रसङ्गः न भवति। न गायत्री स्थावकत्वेन योजयितुं शक्यम् इति गायत्री श्रुतिरपि अनन्यथा सिद्धा नान्यत्र योजयितुं शक्या। तत्र गायत्री श्रुतिः अपि अनन्यथा सिद्धा न अन्यत्र योजयितुं शक्या इत्याशङ्क्य अन्यथा सिद्धि उपादकत्वेन तथेत्यादि सूत्रांशं व्याचष्टे। किन्तु गाय्ये तथा चेतो अर्पण निगदात् तथा हि दर्शनम्। अनेन तथा इति शब्दो गायत्री सादृश्यपरः। चेतो अर्पणम् अनुसन्धानं निगदोपदेशति व्याख्याः। गायत्री इति चेतो अर्पण निगदात् अनेन यथा प्रणवः सर्वभूतानां सर्ववेदानां सारतत्वं प्रकाशते तेन चित्तसमाधानं मुमुक्षूणां विधीयते। एवमेव गायत्री त्रिपदी वेदसारः इति मन्यते। गायत्री मंत्रेण चित्तस्य अर्पणम् अविच्छिन्न तैलधारा प्रवाहवत् चेतो अर्पण निगतात्। चेतसः अर्पणम् अनेन मंत्रेण
अर्थात मंत्रोच्चारणेन वा तज्जपस्तदर्थभावनम् इति कृत्वा तस्य मंत्रस्य उच्चारणेन वा अर्थभावनेन वा अर्थभावनया वा गायत्र्याः अर्थभावनया वा एवं कुर्यात्। ततस्तत्र सर्वभूतपादत्वकथनं न गायत्रीस्तावकत्वे अस्य न शङ्क्य तथा इति इत्यादि सूत्रांशं व्याचष्टे किन्तु गायत्री अनेन तथा इति शब्दो गायत्री सादृश्यपरः द्विवारं तथा आगच्छति। छन्दो विधानान्नेति चेत न तथा और छन्दो विधानान्नेति चेत न तथा चेतो अर्पण निगदात् तथा ही दर्शनम्। ये तथा द्विवारं कथम् आवृत्तम्? गायत्री सादृश्य पर चेतो अर्पणम अनुसंधान निगदैक उपदेश व्याख्या एवं च गायत्री सादृश्यानुसंधानार्थम परमेश्वरे गौणौ परमेश्वरे गौणो अयं गायत्री शब्दः इति युक्तं भवति। किन्तु गायत्री सादृश्यम् इत्या कांक्षायामाह तथेति चतुर्विंशत्यक्षरा गायत्री सा षडक्षैः चतुष्पदा अपि अस्ति। ये चतुष्पाद चतुर्विंशति अक्षरा गायत्री षडक्षरैः पादैः चतुष्पाद अपि अस्ति। प्रायशः त्रिपदी त्रिपदा एव प्रसिद्धं किन्तु कृष्णयजुर्वेदे अन्यत्र ऋग्वेदादौ अस्य चतुर्विंशति अक्षरेषु षट् पादानि कल्पयित्वा पादचतुष्टयम् अपि केषाञ्चित् मते भवति। तद्वद् परमेश्वरोऽपि चतुष्पादिति तत्सादृश्यमित्यर्थः। पादचतुष्टय वत्वेन प्रसिद्धेषु छन्दोन्दरेषु गवादिषु च सत्सु अपि क्वचित् तथात्वेन दिष्टायाः गायत्र्या उपादानं तत्सादृश्यरूपमेव ब्रह्मणश्चतुष्पादत्वम् अनुसन्धातव्यम् इत्येतदर्थं यथा भूयो अङ्गकला अंगकलापवत्वेन प्रसिद्धेषु इष्टि पशुसोमेषु सत्स्वपि कौण्डपायिनामयने कर्मणि अग्निहोत्र नाम उपादानम् अग्निहोत्र सादृश्य रूपम् एव अंगजातम् अनुष्ठातव्यम् इत्येतदर्थम् इति भावः। तत्र कौण्डपायिनाम अयने पशुसोमे कौण्डपायिनामयने कर्मणि अग्निहोत्र नाम नामोपादानम् अग्निहोत्र सादृश्य रूपम् एव अंगजातम अनुष्ठातव्यम। साक्षात अग्निहोत्र सदृशम कश्चित् कृत्य विशेषः भवति तद्भवति अग्निहोत्र सदृशम। तो एवं सादृश्यार्थे अपि ये द्वितीयवारं यत् तथा इति तथा यद् द्वितीयवारम् आवृत्तं चेतो अर्पण निगदात् तथा ये दर्शनं तद्भवति सादृश्ये अर्थे। यद्वा प्रसिद्धां त्रिपादमेव गायत्रीं षष्ठी त्रिष्टुभो माध्यन्दिनं समनम् इत्युक्तरीत्या षट्सु अक्षरेषु पादकल्पनया चतुष्पादाम् अनुसन्धाय तत्सादृश्यरूपं ब्रह्मणि चतुष्पादं तदा सोऽयमात्मा चतुष्पाद। ब्रह्मणि आत्मनः पुरुषस्यपि चतुष्पादत्वं शास्त्रान्तरे कस्मिंश्चित् प्रकरणविशेषे उक्तम्। अनया दिशा वाग्वै गायत्री वाग्वा इदं सर्वं भूतं गायति च त्रायते च इत्येतदपि वाक् खलु सर्वं गायत्य विधत्ते हिताहितोपदेशेन त्रायते च अतो वा अमूषां गायत्री गानत्राण साधनीत्येवं वाग्रूपत्वं गायत्री शब्द यौगिकार्थं वा प्रसिद्ध गायत्र्यामनुसन्धाय तत्सादृश्यं ब्रह्मणि अनुसन्धातव्यम् इत्येतत् अर्थं वाग्वा इत्यादिकं गायत्र्या विशेषणं न ब्रह्मण इति व्याख्याने यौगिकार्थप्रदर्शनम् अपि उपपद्यत इति तदुपपत्तिर्भाष्ये न प्रदर्शिता। द्वितीया शंका वाग्वै गायत्री इत्यादि
तो द्वितीय तथा पदम मादृशी अर्थे कथम भवति तो पशुसोमीये कौंडपायिनां पशुसोमीये यथा कौंडपायिनां सोमीये यथा अग्निहोत्रम इति पदम पदे सादृश्यं वर्तते न तो अग्निहोत्रम किन्तु अग्निहोत्र सदृशं किमपि जुह्यात् एवमेव इहापि चेतो अर्पण निगदात् तथा हि दर्शनम तथा नाम तथा सादृश्ये अर्थे वर्तते। तो अत्र अपरः अत्र विप्रतिपत्तिः वर्तते यत् गायत्री नाम तत्र नैरुक्तिकी व्युत्पत्ति गायत गायन्तं तायत् त्रायते तस्मात् गायत्री त्वं ततः स्मृता वर्तते न वा गानत्राणधर्मात् गायत्री तो अनया दिशा वाग्वै गायत्री वाग्वा इदं सर्वं भूतं गायति च त्रायते च वाक् खलु गायत्र्यविधत्ते तत्र गायनमात्रेण त्राणं न भवति तदेकः आख्यायिता न मृषा शान्तं यदवन्ति देवाः ये अन्यत्रापि वर्तते देवता लघुहस्तेन कस्यचित् रक्षणं न कुर्वन्ति किन्तु आत्मरक्षार्थं मतिं प्रयच्छन्ति एवं गायत्र्याः अर्थभावनया तादृशी मति उत्पद्यते येन व्यसनम् अपगच्छेत् कष्टं वा अपगच्छेत् भीतिः न स्यात् एवं गायनत्राणधर्मः न तु गायत्री साक्षात् कस्मैचित् लघुहस्तेन कस्यचित् परित्राणं करोति क्यों जी शिवम मणि जी जी स्वामीचरण ते रक्षा कवचादीनामपि एवं विधः ये वर्तते किं नाम रक्षा कवचानामपि एवमेव रहस्य ईदृशमेव रहस्यं वर्तते जी गायत्र्या विशेषणं न ब्रह्मणा तैव गायनत्राणधर्म तत्र ब्रह्मणा न भवति ब्रह्मणा निर्विशेषत्वात् ब्रह्मणि तत् सद्वितीयत्वाभावात् स्वपरभावाभासकत्वाभावात् ब्रह्मणा कश्चित् रक्षकः ब्रह्म कमपि न रक्षते तत्र सद्वितीयत्वं नास्ति यद्यपि आत्मानं रक्षेत् ओम इत्येतत् आत्मानं जुगुप्सेत तत्र आत्मनः रक्षा इति भवति आत्मलाभः एव आत्मरक्षा आत्मनः आत्मप्रहाणं भवति आत्मनः अज्ञानं तो एवं विधा रक्षा अत्र न प्रासंगिकम् ब्रह्मणि अनुसन्धातव्यम् इत्येतदर्थ वाग्वा इत्यादिकं गायत्र्या विशेषणं न ब्रह्मण इति व्याख्याने यौगिकार्थ प्रदर्शनम् अपि उपपद्यत इति उपपत्तिरभाष्ये न प्रदर्शिता भाष्ये यत्र श्रीगण्ठभाष्ये यौगिकार्थ प्रदर्शनम् अपि सम्भवति कथं गायनत्राणधर्मत्वात् तो तत्र गायत्री छन्दोविधानम् एव तावत् स्यात् गायनं छन्दस एव तावत् भवति छन्द एव गीयते ये उपपत्तिः भाष्ये न प्रदर्शिता तथा हि दर्शनम् इति सूत्रांशं व्याचष्टे तथा इति अच्छा न प्रदर्शिता इति नाम अत्र उक्तानुक्त दुरुक्तानां चिन्ता अत्र केवल वार्तिकम् अपि अत्र वर्तते यद् भाष्ये न उपपत्तिः न प्रदर्श्यता तत्ताम् उपपत्तिम् अपि अप्पय्यदीक्षितेन शिवार्कमणिदीपिकायां व्याख्या सा ताम् अनुपपत्तिं प्रदर्श्य तस्याः समाधानं कृतम् अनुपपत्तेः समाधानं कृतम् तथा हि वायुर्वाव संवर्गः प्राणो वा संवर्ग इति संसर्ग संवर्ग विद्यायां वायुः तस्मिन्नप्ययन्तो अग्निसूर्यचन्द्रस चन्द्र आपश्चेत्यधिदैवतं पंच प्राणस्तस्मिन् अप्ययवन्ति वाङ्मनश्चक्षुश्रोत्रं चेत् अध्यात्मं पंच यस्य कृते संवर्ग विद्या ईरैक्वः
सुयुज्वा रैक्वः रैक्वः अजातशत्रवे ये संवर्ग विद्यां ग्राहितवान् वायुर्वाव संवर्गः प्राणो वाव संवर्गः एषु दशसु संख्या साम्य रूप दशाक्षर छंद सादृश्य अनुसंधानार्थम तदवाचिनो विराट छंदस्य प्रयोगो दृश्यते संवर्ग विद्याया एवं यहाँ भी ब्रह्मणि गायत्री शब्दस्य प्रयोगः इत्यर्थः इदमत्र वक्तुं शक्यम् तत्र प्राणादीनां तद्दशानां व्यपेक्षया दश संख्या साम्य रूप दशाक्षर छंद सादृश्यानुसंधान अनुसंधानार्थम तदवाचिनो विराट छंदस्य प्रयोगो दृश्यते एवं यहापि ब्रह्मणि गायत्री शब्दस्य प्रयोगः इत्यर्थः इदमत्र वक्तुं शक्यं गायत्री शब्दो अत्र प्रकरणे गायत्री अवच्छिन्न परमेश्वर परा इति तत्र अवच्छिन्न रूपे अननवय्यपि सार्वात्म्यम अनवच्छिन्नत्व स्वरूपे तस्मिन् वस्तुगत्या गम्येतेव अन्वेत्येव वस्तुगत्यापि अन्वेति इति गायत्री शब्दः गायत्री अवच्छिन्न परमेश्वर परः तत्र अवच्छिन्न रूपे अनन्वय्यपि सार्वात्म्यं गायत्र्या यत् सार्वात्म्यं गायत्री ब्राह्मणस्य ये भूमि अंतरिक्ष भूमि अंतरिक्षद्यो इति अष्टाव अक्षराणि एवं अनया रीत्या तत्र गायत्र्याः सर्वात्मकत्वं सार्वात्म्यम् अनवच्छिन्न स्वरूपे तस्मिन् वस्तुनि वस्तुगत्या अन्वियति तथा दहर विद्यायां दहरोऽस्मिन् अन्तराकाश इति यत् इति दहराकाशावच्छेदात् अल्पत्वेन उक्ते तस्मिन् यावान् या अयमाकाशः यावान् वा अयमाकाश इति उच्यमानं भूताकाश साम्यं यथा शाण्डिल्य विद्यायां येष आत्मा अन्तर्हृदये अणीयान् हृदयावच्छेदात् अणीयस्त्वेन उक्ते अस्मिन् देश म आत्मा अन्तर्हृदये जायान् दिव इत्यादिना उच्यमानं जायास्त्वम् अणोरणीयान् महतो मह्यान् अत्र ईयसुन प्रत्ययः भवति जायान् अर्थात अंतर्हृदये जायान् अंतर्हृदये ततोपि अधिकं त्रिपाद तत्र किं वर्तते पादोस्य अग्रे वृक्षस्य उदाहरणं दीयते वृक्षोपरि स्थितः पक्षी वृक्षेऽपि स्थितः वृक्षात् उपरि यदि उड्डीनः तर्हि वृक्षोपरि अपि वर्तते एवमेव अत्रापि जायान् अणीयान् इति अत्र ईयसुन् प्रत्ययः सर्वव्यापकत्वे अर्थे वर्तते इत्यादिना उच्यमानं जायास्त्वम् अवश्यं च अत्रापि एवमेव सार्वात्म्यम् उपपादनीयम् अत्रापि गायत्र्याख्यः परमेश्वरो हृदय एव उपासनीय इति हृदय सुहिरेषु उपासनीयानां प्राणादीनां तद्वारपालकत्वकीर्तनादवसीयते सूत्रमप्यस्मिन् अर्थे महद्भिर्योजितम् अत्र द्वितीया अत्र पूर्वपक्षः किं वर्तते सूत्र ये एकस्तु ये गायत्री परः वा और सार्वात्म्यं परमेश्वरस्य सार्वात्म्य गायत्र्यावच्छिन्न परमेश्वरस्य सार्वात्म्यम् अनवच्छिन्न रूपे तस्मिन् वस्तुगत्या अस्त्येव इति तत्र न पृथक्तया मीमांसनीयम् अवश्यं च अत्रापि एवमेव सारवात्म्यम् उपपादनीयम् अत्रापि हि गायत्री परमेश्वरो हृदय एव
उपासनीय इति हृदय सुशिरेषु उपासनीयानां प्राणादीनां तद्वारपालकीये दहर विद्यायाम् अस्य विस्तरः वर्तते। सूत्रम् अप्यस्मिन् अर्थे महद्भिर्नियोजितम्। चेतो अर्पण नियतात् तत्र छन्दो विधानानि इति चेत् तथा तेन गायत्री अवच्छिन्न प्रकारेण ध्यानोपदेशात् तथा अन्यत्र अपि इतं हि एव बहुऋचाः महत् युक्ते मीमांसन्त इति आदौ कार्यविशेषावच्छिन्न परमेश्वरोपासन दर्शनम् अस्ति इति पूर्वयोजनायां च नैवं विषय वाक्यस्वारस्यानुगुण्यम् अस्ति। ये पंक्ति स्पष्टं भवति न वा? तथापि तथा अन्यत्र अपि एतं हि एव बहुऋचाः एतम् एव तत्र एतम् इति नपुंसक व्यपदेशेन एतं हि एव बहुऋचाः एतं नाम ब्रह्म बहुऋचाः महत्युक्ते मीमांसन्त इत्यादौ कार्यविशेषावच्छिन्न परमेश्वरोपासन दर्शनम् अस्ति इति पूर्वयोजनायां न चैवं विषयवाक्यस्वारस्य अनुगुण्यम् अस्ति। तथा हि गायत्री शब्दस्य परमेश्वरे गौणत्वम् उपरि गृह्यते। गौणतायां गायत्रीगतं वत्वरूपं सादृश्यं निमित्तम् इति कुतो अवगन्तव्यम्? न तावत् चतुष्पदा इत्यस्य गायत्री छन्दो रूप सादृश्य प्रतियोगी गायत्री छन्दो रूप सादृश्य प्रतियोगी विशेषणत्व बलात् तस्य भूत पृथ्वी शरीर हृदयात्मक पादचतुष्टयवत्वार्थकत्वस्य छन्दो रूप गायत्र्याग्रिमे सूत्रे सूत्रकृतैव वक्ष्यमाणत्वात् नापि स्वतः प्रसिद्धिबलानि गायत्रीषु त्रिपादत्वस्यैव प्रसिद्धेः। तत्र नापि स्वतः प्रसिद्धिबलात् गायत्रीषु त्रिपादत्वस्यैव प्रसिद्धेः न च कविसमय प्रसिद्धिफलात्। कीर्ति धावल्यादिषु इव गायत्री चतुष्पादत्वे तद असंप्रतिपत्तेः न च क्वचित् दर्शनबलात्। त्रिपदी वा चतुष्पदी वा तत्र अत्र विवादः चलति। न क्वचित् दर्शनबलात् प्रादिगस्य पठितुं शक्यते जी शिवमणि जी? जी जी स्वामी चरण। न क्वचित् दर्शनबलात् गायत्री चतुष्पादत्वे तदसंप्रतिपत्तेः। तत्र यस्तने अनेन भवि भट्टमहाभागेन पठितं गायत्री अस्ति द्विपदी त्रिपदी चतुष्पदी अपद्यसे चतुष्पद्य पद्यसे नहीं पद्यसे नमस्ते तुरीयाय दर्शताय पदाय परुरसे सावधो माम प्राप्त प्रापदिति। तत्र एकपदी भवति मन्ये दैवी गायत्री आसुरी गायत्री प्राजापत्य गायत्री याजुष गायत्री। जी याजुष गायत्री त्रिपदी भवति चतुष्पदी वा? याजुषां षट् इति स्वामी चरण। इदानीं मैं अत्र प्रेजेंट अपि कृतम् अस्मि स्वामी चरणः। छन्दस्सूत्रम् अस्ति। पैङ्गशनरुद्र जी अत्र अस्ति। दैव्येकम् आसुरी पंचदश प्रजापत्याष्टौ यजुषां षट्। दृश्यते वा स्वामी चरण? आगता चाक्षाणि ग्लप इत्यादि गुरूनि लक्षणानि प्राजापत्या अष्टौ साम्नां द्विः ऋचां त्रिः जी तेन त्रिगुणिता। ये प्राजापत्या गायत्री अष्टाक्षरा भवति। यत्र क्वचित् गायत्रीयं तच्चतुर्थ्यां पंक्ति
प्रथमे कोष्ठे प्राजापत्या शब्दं व्यवस्थाप्य द्वितीये अष्टसंख्या यजुषां षट् जी यजुषां गायत्री षट् तो प्राजापत्य गायत्री ये शुक्ल यजुर्वेदे प्राजापत्य गायत्री एव स्वीक्रियते। जी चलो ये मूलम स्थापितम मूल अच्छा अच्छा। छंदो विधायी शब्दः सादृश्यादर्थान्तरे सादृश्य कुतस्मादागतः तथा इति पदस्य तृतीयवारं प्रयोगात् शब्दः सादृश्यादर्थान्तरे प्रयुज्यमानो दृश्यते यथा संवर्गविद्या विद्यायां देवायेते पंचान्ये दश सन्तस्तत्कृतम् इत्युपक्रम्य सैषा विराट इत्युक्तम् तथा च सर्वात्मकतया परमेश्वरस्य लिंगेन गायत्री प्रकरणबाधः अतः परमेश्वर एव ज्योतिः न तु गायत्री नामधेयः कश्चित् छन्द विशेषः। रोनम् जी इदा अग्रे पठ्यताम्। न च कवि समय प्रसिद्ध न च क्वचित् दर्शन बलात् प्रायिकस्य प्रसिद्धि सादृश्यस्य एव सादृश्योक्ति ग्राह्यत्वात् तत्र प्रसिद्धि सादृश्यं त्रिपदी एव वर्तते गायत्रीषु त्रिपादत्वस्य एव प्रसिद्धि कथं जी यथासु त्रिपदां जपेत् जी तो अन्यथा अच्छा तत्र प्रायिकस्य प्रसिद्धि सादृश्यस्य एव सादृश्योक्ति ग्राह्यत्वात् गायत्री चतुष्पादत्वे तदसंप्रतिपत्तेः कवि समय प्रसिद्धिरपि प्रमाणं भवति सर्वत्र गायत्री छन्दसा त्रिपदा एव त्रिपदी इति पदेन गायत्र्या एव ग्रहणं भवति न वा जी समीचीनं तत्र वर्तते प्रायश्चिते अवकीर्णे वगायासु यदासुः त्रिपदां जपेत् श्रीमद्भागवते त्रिपदा एव वर्तते वेदादिर्वेदमाता च तत्र वेदमाता रूपेण अपि गायत्र्या एव उल्लेखः वर्तते न क्वचित् दर्शनबलात् अत्र प्रायिकस्य चैत अन्यथा वराहं गावो अनुधावन्ति इत्यत्र वायसस्यापि वराह शब्दार्थत्वपत्या यववराहादिकरणविरोध प्रसंगात् यदि प्रसिद्ध सादृश्योक्तिः न गृह्णीयात् चेत् तर्हि वराहं गावो अनुधावन्ति इत्यत्र वायसस्यापि वराह शब्दार्थत्वापत्या वराह पौत्री पौत्री किं वदति सूकरः गावो अनुधावन्ति इति तत्र वराह शब्दस्य काकपरः वायसपरः अर्थः कुर्यात् चेत् का हानि तर्हि एव न क्रियते यतोहि प्रसिद्धसादृश्यस्यैव सादृश्योक्तिः गृह्यते औपाधिक्याः कस्यचित् घोरद्वीपात्वसंभवेन वायसे तत्सादृश्योपपत्तेः एतेन प्रसिद्धगायत्र्यां चतुष्पाद पादत्वकल्पना पक्षोऽपि अपास्तः प्रसिद्धायां गवि वामदक्षिणभागस्तयोः द्वयोरुदयोः पादयोः ऐक्यारूपेण द्विपात्वकल्पनया वायसे इति अत्र किं ये काक्वा प्रसिद्धसादृश्यस्य एव सादृश्योक्तिग्राह्यं भवति अप्रसिद्धसादृश्यस्य न च क्वचित् तत्र दर्शनबलात् और प्रायिकस्य प्रसिद्धसादृश्यस्य एव सादृश्योक्तिः गृह्यते नो चेत् घोषोऽपि द्विपात्वकल्पना स्यात् कथं यदि उभयोः पार्श्वयोः द्वयोः एकैकं पादः इति परिकल्प्य द्विपादः गौ इति स्यात् तद्न सम्भवति कथं प्रसिद्धसादृश्यस्यैव सादृश्योक्ति ग्राह्यत्वम्
तस्मात् इह गायत्री शब्दस्य गायत्री शरीरक परमेश्वर परत्वस्य उपपन्नत्वात् तद्विषयतया सूत्र व्याख्यानस्यापि भाष्यान्तरदृष्टस्य उपलक्षणमिदं भाष्यकारकृतं सूत्र व्याख्यानम् इति दृष्टव्यम्। अच्छा जी, किंचित उपरि सार्यताम्। गायत्री शब्दस्य सादृश्यपरत्वेन व्याख्यानेभिः पादचतुष्टयवत्वेन सादृश्यवर्णनं षाड्विध्येन सादृश्यस्य अपि उपलक्षणम् इत्यन्योपलक्षणत्वम् आश्रयणीयम्। सहोपात्तयोः चतुष्पदत्व षाड्विध्ययोः अन्यतरेणैव सादृश्यं विवक्षणीयम् इत्यत्र विनिगमनाविरहात् षड्सु अक्षरेषु कल्पितैः पादैः चतुष्पादत्वस्यैव कल्पितेषु चतुर्षु पादेषु प्रतिपादं षड्भिरक्षरैः प्रसिद्धेषु त्रिषु पादेषु अग्रे किं लिखितं पठ्यताम्। त्रिषु पादेषु षड्भिरथैर्वा षड्विधस्यापि सम्भवाच्च। लिंगेन इति ब्रह्मश्रुत्योः अपि उपलक्षणम्। प्राथमिकत्वात् अनन्यथा सिद्धत्वाच्च लिंगस्य विशिष्य ग्रहणम्। गायत्री प्रकरणबाध इति। गायत्री शब्दस्य परमेश्वर परतया उपपादितत्वात् गायत्री वा इदं सर्वं भूतम् इत्यादि संदर्भस्य गायत्री प्रकरणत्व बाध इत्यर्थः। एवं गायत्री विषय संदर्भे एकवाक्यतया श्रुति संघटिते तदुपरितन संदर्भे दृष्टैः श्रुतिलिंग गायत्री न छन्दः परमेश्वर इति प्रसादितम्। तत्संदर्भगत लिंग बलेन अपि तथा अवशीयत इति एतदर्थत्वेन उत्तरसूत्रम् अवतारयति। भूतादिपाद व्यपदेशोपपत्तेश्च, ये भूतादि, ये पृथ्वी तेज वायु आकाशाव इति अष्टाव अक्षराणि एवं अग्रे गायत्री ब्राह्मणे और अन्यत्र अन्यत्र स्मात् उदाहरितं वर्तते। तत्सन्न लिंगबलेनापि तथावसीयत सैषा चतुष्पदा इति व्यपदेशः तेषां ऋचि अत्र अर्थवशेन पादव्यवस्था इति उक्तरूप पादचतुष्टयवत्वेन न भवति, किन्तु प्राग वर्णित भूतादि रूपांश चतुष्टयवत्वेन भवति। ये पाद व्यवस्था उक्त रूप पाद चतुष्टयवत्वेन न भवति। उपरि यद् गायत्री चतुष्पदा गायत्री इत्यस्य उक्तम्, अतैव अत्र पाद व्यवस्था न भवति, किन्तु प्रागवर्णित भूतादि रूपांश चतुष्टयेन। भूतादि रूपं किं? गायत्री वा इदं सर्वं भूतम्। भूतम् इत्यादि संदर्भरीत्या पादचतुष्टय व्यवस्था भवति इति विशिंशितुम् अग्रिमं सूत्रं प्रवृत्तम्। भूतादिपादचतुष्टय भूतादिपाद व्यपदेशोपपत्तेश्च। शोभनम् जी। किञ्चिदिच्चिदिगगनचन्द्रिका अवलोक्यते। पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गम् चिद्व्योमस्फारनाद रुचिविसरलसद्बिन्दुवक्त्रोर्विमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्यूयं हठात्वः शमयतु दुरितं शक्तिजन्मा गणेशः। तो चक्रपञ्चकं वाहपञ्चकं कलापञ्चकम् इत्यादि रूपेण भगवत्याः कालकर्षिणी अंबिकायाः रूपं अनुद्य तदनन्तरम् इदानीं भगवत्याः प्रणवात्मकं रूपं अविधाय इदानीं कालकर्षिणीं मां स्तुत्य अभिमुखीकृत्य मनसा नमति।
तो ये आदौ भगवत्याः महिमानं निरूप्य तदनन्तरं तादृशीं त्वां नुमः इति मनसि निधाय कविना मनसि निधाय भगवत्याः स्तवनं अत्र विधीयते। एवं मातुः पञ्चवाह पुष्पोपन्यासेन पञ्चवाह वपुष्टोपन्यासेन साकारां तां प्रति गन्धकर्तुर् नतिः व्यज्यते। अथ साम्प्रतं भानुशीतकरवह्निकुण्डली बिन्दुरूपं परावरभावेन स्थितं चक्रपञ्चकं पराशक्तेरेव स्वरूपभूतं येषु ध्याननिश्चलाः साधका न कालवश्यतां यान्ति। तत्र पुरा प्रोक्तं कालवश्यतां कालकर्षिणी नाम कालात् संकृष्य कालात् आकृष्य स्वभक्तान् स्वकालातीते स्वरूपे नियोजयति अतैव कालकर्षिणी इति रुद्रशक्तिः कालात् तान् कर्षयति स्वसन्निधौ स्थापयति तया हि साधकानुग्रहपरतया चक्रपञ्चकरूपेण पराम्बायाः स्थितिः सूच्यत इति आगमसिद्धान्तम् अनुवदन् कालकर्षिणी व्यपदेश्याम् कालकर्षिणी मुम्बां सत्त्वा अभिमुखीकृत्य नमति। भानुशीतकरवह्निकुण्डली भानुशीतकरवह्निकुण्डली बिन्दुसूत्रितपरावरस्थला बिन्दुसूत्रितपरावरस्थला रुद्रशक्तिरिह कालकर्षिणी रुद्रशक्तिरिह कालकर्षिणी पत्कपञ्चविधवृत्तिसूचिनी। त्वत्कपञ्चविधिवृत्तिसूचिनी। हे भगवती, ये कुंडली भवति भानुशीतकरवह्निकुण्डली। एकः एकः वलयः भानुः, द्वितीयः चंद्रमा, तृतीयः वह्निः, अर्धेन्दु और बिंदु। सूत्रित परावरस्थला परास्थला वरास्थल परावरस्थला मन्ये अत्र परावर भाव उत्तराधर भावेन एक आगमे ऊर्ध्वकुण्डली भवति और अधःकुण्डली भवति। तो ऊर्ध्वकुण्डलिनी भवति अस्मिन् आरोहावस्थायाम् और अवरोहावस्थायां भवति अधःकुण्डलिनी। तो पूर्व परावरस्थला कुण्डली रुद्रशक्ति या कालकर्षिणी तत् तया किं सूच्यते त्वत्क पञ्चविधवृत्तिः तव पञ्चविधवृत्तिः अनेन पञ्च पंचात्मिकया कुण्डलिन्या सूच्यते इति यस्य पदसंगतिः। हेयम्ब यह निर्देहे शरीरे स्वशरीरे शरीर अर्थात कुंडलिनी पुरा प्रोक्तम अस्माभिः श्रीमद्भागवते देवी भागवते योगिनां शरीरे भगवती कुंडलिनी रूपेण निवसति। यह निर्देहे योगिनां योगिदेहे भानुशीतकरवह्निकुण्डली बिन्दुसूत्रित परावरस्थला भानुशीतकर भानु चंद्रमा अग्नि कुंडली रूप बिंदु रूपैः चक्रैः सूत्रितं ये पंचविधा ये तत्व ततक पंचविध वृत्ति सूचिनी इत्यनेन चंद्रमा सूर्यः चंद्रमा अग्निः कुंडली बिंदु एवं पंचविध रूप चक्रैः या पंचविध वृत्तिः भगवत्या सूच्यते। परावरस्थलम् उत्तराधर भावेन स्थितं स्थलं स्थानं यया सा तथा भूता तदक पंचविध वृत्ति सूचिनी तव या चक्ररूपेण पंचविधा वृत्तिः स्थितिः तस्या सूचिनी ज्ञापिका कालात् कर्षति साधकानि इति व्युत्पत्त्या कालकर्षिणी पदव्यपदेश्या। अस्माकं क्रमे कालकर्षिणी भवति परमायुः प्रदा। परमायुः प्रदा कालकर्षिणी यतो हि अनेन अल्पायु बाधा नश्यति कालकर्षिण्या उपासकानाम्। अत्र तु परमायुः नाम कालातीते यत् कालत्रया अनवच्छिन्ने स्वस्वरूपे स्थापयते अतएव कालकर्षिणी। पराम्बा एव कालकर्षिणी नाम्नी नावस्थिता स्यात् तदा कथं तत्र समाहितानां साधकानां कालातिक्रमः स्यात्। समनी उन्मनी दशायां स्थितः योगिनः योगी कालमध्ये कालातीतः भवति। तो यदि कालकर्षिणी भगवती समनावस्थायां निपतितं योगिनं ततः आकृष्य उन्मनी अवस्थायां
स्वकीय उन्मनी अवस्थायां न नियोजयेत् तो तर्हि तस्य योगिनः अमृतत्वं कालस्य वञ्चकत्वं कालातिक्रमणं तदानीमपि न सिद्ध्यति। तत्र महानय प्रकाशः अत्र उदाहरितं कुण्डलिन्याम् आवृतपञ्चक रूप प्रणवाकार उल्लास एव पंचात्मक विश्वव्यापत्या स्थितः इति अत्र विश्वस्य पंचात्मकत्वं पंचभूतात्मकत्वम् एव। विश्वस्य पंचभूतात्मकत्वं पंचात्मकत्वं पंचभूतात्मकत्वम् एव। पंचभूतात्मकत्वेन एतन् महानय ग्रन्थदर्शनेन कुण्डलिन्यां स्थितस्य चक्रपञ्चकस्य प्रणवाकारपञ्चकस्य सारूप्यं स्फुटं प्रतीयते। तो कुण्डलिन्याम् येषां चक्राणां प्रतिनये महानय संप्रदाये कुण्डलिन्यां किं भवति, अधः कुण्डलिन्याम् एक द्विकुण्डली भवति। एकः ये सार्धवलयं दीयते, तदनन्तरं मध्ये एका रेखा दीयते, रेखा एवं दीयते, तदनन्तरं पुनः द्वितीया कुण्डली। तस्य प्रतीक लेखनावसरे एक सार्धत्रिवलयं, तत्र एका रेखा दीयते, ऋजुरेखा, तस्य हस्तात् पुनः रेखात्रयं दीयते। तस्य रेखायाः उपरितना कुण्डलिनी वर्तते ऊर्ध्वकुण्डली और अधस्तनीया अधःकुण्डली। एतान् महानय ग्रन्थदर्शनेन कुण्डलिन्यां स्थितस्य चक्रपञ्चकस्य प्रणवाकारपञ्चकस्य च सारूप्यं स्फुटं प्रदीयते। पंचप्रणवा, अत्र पंचप्रणवाः अस्मदादीनां रीत्या रमा रमा शक्तिबीजं, कामबीजं, वाग्भवबीजं और त्रिशूलबीजम् एतान् आहत्य शक्तिप्रणवपञ्चकं पंचप्रणव इति नामधेयः भवति। अन्यत्र तु अकार उकार मकार नादबिन्दु इति एतान् आहत्य प्रणवाकारपञ्चकं भवति। क्वचित् मृगेन्द्रागमादौ मकुटागमादौ अकार अकार उकार अकार अकार आकार इकार इति प्रासाद उपेतस्य अस्य नाम भवति पंचप्रणवः। तत् शैवानां पंचप्रणवः किञ्चित् भिन्नम् इव भवति। गूढकुण्डलिन्या शिखा अग्रभागः, तदुपरि स्थितं बिन्दुचक्रं, तस्य पार्श्वे नादचक्रं, प्रसादस्तु प्रणवस्य अर्धमात्ररूपम्। प्रायशः आगमेषु अथर्वणप्रणवः एव प्रमाणी। अथर्वणप्रणवः भवति चतुर्दशमः स्वरः सानुस्वारः। चतुर्दशमस्वरस्य सानुस्वारस्य तस्य उपरि नादस्य उपरि चक्रं घोष इति ऊर्ध्वे बाडव वह्निचक्रं भवति, तस्यापि ऊर्ध्वे बिन्दुचक्रं, ततोपि उपरि नादचक्रं, नादचक्रस्य उपरि भवति अर्धमात्रारूपः एव प्रासादः वा। ध्यात्वा निर्बीजसमाधिकाले यस्मिन् स प्रासाद इति व्युत्पद्यते, तादरूप्यमापन्नो भवति प्रसादेन सा चार्धमात्रारूपा चितिशक्तिः। तदुक्तं सप्तशक्त्याम् अर्धमात्रा स्थिता नित्या या अनुच्चार्या विशेषतः। षडक्षर प्रणवे रामः अकारः प्रथमाक्षरः, अकारः भवति कंठ्यम्, उकारः भवति औष्ठ्यम् ओ कंठौष्ठ्यम्, मकारः भवति, मकारः कुतस्मात् उच्चार्यते, नासिका च मकारः मा नासिका औष्ठ्यम् उपध्वनीयानाम् ओष्ठौ सम्पद औष्ठ मकारस्य औष्ठ अर्धमात्रायाः तत्र अर्धमात्रा चतुर्थाक्षरो भवति अर्धमात्रा। अर्धमात्रायाः उच्चारणं न शक्यते, तर्हि उपगिया अनुच्चार्या विशेषता। बिन्दुः पञ्चमाक्षरो भवति, नादः षष्ठाक्षरो भवति। तदिदं यदकुण्डलिन्यां चक्रषटक तन्मातुरुपलब्धिस्थानत्वेन अनुक्लृप्तम्। अद्रूयतां भगवत्याः निवासः कियत् सूक्ष्मं वर्तते। आदौ इडा भवति, पिङ्गला भवति, सुषुम्ना भवति, सुषुम्नायाः
एव दर्शनं केषाञ्चित् भाग्यमतां कृते सुलभम् योगतारावल्यां योगकुण्डलिनी उपनिषदि लिखितं यदानीं सुषुम्नानाड्याः यदानीं दर्शनं भवति योगी अनेकानेक जन्मनां सञ्चितेभ्यः पाप्मभ्यः योगी मुक्तः भवति तस्याः सुषुम्नायाभ्यन्तरे भवति वज्रिणी वज्रिण्याभ्यन्तरे चित्रिणी चित्रिण्याः अभ्यन्तरे भवति कुण्डलिनी कुण्डलिन्याः अभ्यन्तरे भवति प्रणवस्य पंचमात्रा षट्चक्राणि ये प्रायशः सर्वो जनाः पुस्तकम् अधीत्य चित्रम् अवलोक्य कुण्डली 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 इति ब्रुवाणाः बहवः उपलभ्यन्ते कथम् पुस्तकम् अधीत्य ईदृशः कोऽपि न अवशिष्टः यस्य कुण्डलिनी न जागृता किन्तु कुण्डली क्व भवति इति आगमरहस्यागमेभ्यः ज्ञातुं शक्यते प्रणव जपः तदर्थभावनारूपं कुण्डलिन्यां चक्रषटकध्यानरूपं कुण्डलिन्याभ्यन्तरे भवति यत् षट्चक्रं कमलमुदितं तस्य या कर्णिकाख्या तस्मिन्नन्तः यत्तदोङ्कारपीठः तस्मिन्नन्तः कुजभरणतां कुण्डलीतः प्रवृत्तां श्यामाकारां सकलजननीं सन्ततं सन्निधत्ता कुण्डलीतः प्रवृतस्य यत् कमलमुदितं तस्य या कर्णिकाख्या उत्तरप्रायशः षट्चक्रम् इत्यस्य अर्थः सर्वो जनाः स्वादिष्टानचक्रम् एव स्वीकुरुते किन्तु षट्चक्रं कुण्डलिन्यां षट्चक्रं यत् षट्चक्रं कमलमुदितं तस्य या कर्णिकाख्या षट्चक्रस्य अभ्यन्तरे कर्णिका तस्मिन्नन्तः प्रथितमुदरे यत् किं यत् षट्चक्रं कमलमुदितं तस्य या कर्णिकाख्या तस्यामन्तः प्रथितः इदानीं न स्फुरति बालक कुण्डलीतः प्रवृत्तां तस्मिन्नन्तः प्रथितमुदरे यत्तदोङ्कारपीठः एनम् अस्यैव श्लोकस्य रहस्यम् अत्र निगुम्फितम् कुण्डलिन्यां चक्रषटकध्यानरूपं च मात्र उपायं प्रदर्शयन् एवं निःश्रेयसफलकदुरवगाह दर्शनां मातरं स्तौति तो निःश्रेयसफलं तत्र किं भवति फलगौरवात् यत्नगौरवः भवति न वा अल्पायासेन यत् प्राप्यते तत् तु स्वल्पं फलं विदरति महता कष्टेन महता यत्नेन यत् प्राप्यते तस्य फलमपि महत् भवति एवं निःश्रेयसफलकदुरवगाह दर्शनं निःश्रेयसं तत्र निश्चितं यस्य श्रेयः यद्वा सर्वानर्थनिवृत्तिपरमानन्दप्राप्तिरूपनिःश्रेयसफलं यद्भवति तत्र यत्नविशेषः अपेक्षते तेन यत्नविशेषेण यत्नाति महता यत्नेन या यस्याः भगवत्याः कुण्डलिनी रूपेण षट्चक्रगृहीतां चक्रषटकगृहीतायाः कुण्डलिन्याः यादृशं ध्यानं भवति तस्याः मातुः दर्शनोपायं प्रदर्शयन्नेवं मातरं स्तौति घोषपाडवशिखास्तदुत्तरम् घोषवाडवशिखास्तदुत्तरम् बिन्दुनादयुगलं च यत्पदम् बिन्दुनादयुगलं च यत्पदम् सप्रसादमिह पञ्चभिः शिवे सप्रसादमिह पञ्चभिः शिवे त्वां कलाभिरनुकृप्तम् ॐ अपि त्वां कलाभिर्नुक्लिप्मुक्ति ओङ्कारः तस्य वाचकः प्रणवः तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमः ततः क्षीयते अंतरायाणाम् अभावश्च ये प्रत्यक्चेतनाधिगमः प्रत्यक्चैतन्यरूपिणी संविदात्मिका भगवती
कुण्डलिन्याः अपि ततः किं भवति अधिगमः अधिगतिर्भवति अधिगमः भवति तो सर्वादौ किं घोषपाडवशिखा आसु घोषः तदनन्तरं पाडवशिखा अग्निशिखा तदनन्तरं बिन्दुः तदनन्तरं नादः अत्र अकारादीनां अकारादीनां स्थाने केवलम् एकपक्षः प्रणवः ओमपि इति प्रणवार्थत्वं यद्वा बीजाक्षरत्वं यद्वा भगवत्याः कमपि हृल्लेखा प्रवृत्ति बीजानाम् अत्र एवं विधः व्याख्यानं शक्यते ओम अपि इत्यनेन प्रणवश्च एवं एव प्रणवार्थः अपि एवं ऊहितुं भावयितुं वा शक्यः इति अपि न सूच्यते घोषपाणवशिखा आदौ घोषः आकार उकार मकार तत्र घोषः भवति स्वरसतोऽपि उच्चारणं विना एव यत् स्वरसतो विनदति तस्य नाम भवति घोषः रथघोषः समुद्रघोषः एवं यहापि घोषः पाणवशिखा हकारोत्तरवती ये रकार पाणवशिखा रकारस्य तदनन्तरं तस्य शिखा तस्य उपरि बिन्दुः तस्य उपरि नादः तस्य उपरि नादयुगलं च तत् नादयुगलम् इति युगलम् इत्यस्य नादान्त शक्ति इत्येव अर्थः समीचीनं प्रतीयते किन्तु नादयुगलं यद् प्रोक्तं तस्य व्याख्यातेन कश्चित् अपरः अर्थः कृतम् तदुत्तरं बिन्दुनादयोर्युगलम् इति अर्थः कृतम् उदुत्तरं बिन्दुः नादयुगलं नादनादान्त च यत्पदं सप्रसादमिह पंचभिः शिवे ये पंचानाम एकः घोषः द्वितीयः पाणवः तृतीयः शिखा चतुर्थः बिन्दु पंचमः नादः तो एवं पंचभिः शिवे त्वां कलाभिः अनुकृप्तम् ओम अपि त्वां कलाभिः अनुकृप्तम् ओम अपि अस्य अग्रिमः मन्ये किञ्चित् अत्र सावशेषः प्रतीयते इंदुशूलवृषटङ्गमातृका कालबीजधृतपञ्चभूमिकः लोपसन्धिविहितध्रुवोदयः चिन्मयश्च तव देवी दर्शितः तव चिन्मयः रूपः हे देवी दर्शितः तत्र शूलम् ओकारः वृषभः शिवः तत्र सकारः चन्द्रमा वृषभः वृषो हकारः शिवरूपः टङ्कः मातृका अकारः मातृकाणां टङ्कः पूर्वनिपातः तत्र मातृकाणां टङ्कः टङ्कवल्लयसाधनमकारः वर्णास् तत्र लयं यान्ति यवर्णे वर्णरूपिणी कालबीजं मकारः तत्र कालो म इति एतेद वर्णपञ्चकभूमिः अर्थात् सकार हकारयोर्लोपेन भावना मयेन आहार्येण ऐच्छिकेन सन्धिना तत्र नादः हकार सकारयोर्लोपे सति नादः अवशिष्यते कृतो भूयः निश्चित उदय उदपत्तिर्यस्य तथा भूतः प्रणवरूपतामापद्यमानः सन् चिन्मयः चिन्मयस्तु अत्र स्वार्थे मयड् प्रकृतवचने मयड् इत्यमयडिति योगविभागेन साध्यः योगविभागस्य भाष्या अनरूढत्वे न अप्रामाणिकत्वे तु एवकारार्थे मातृशब्दवन् मयशब्दोऽपि द्रष्टव्यः चिदेव चिन्मय इति मयूरव्यञ्जकारेवत् समासः तव विग्रह शास्त्रेषु दर्शितः तो एतावता क्वासीत् घोषपाणवशिखा तदुत्तरम् इत्यादि आरभ्य और युगलेन युग्मकेन भगवत्याः रूपं चिन्मयश्च तव देवी दर्शितः तव रूपं तव विग्रह दर्शितः इति येषाम् अस्य विचारः श्वः भविष्यति ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दस्वात् परमार्थाववाद प्रणम्यन्ते सहज
नमस्कार. प्रणमिंते स्वामी चरण. नमो. कारण